नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा दैत्यपुरा कश्चन दुर्गमख्यः प्रसादितात् पद्मभवात्तपोभिः अवैदिकं वैदिकमप्यगृह्णान् मन्त्रं समस्तं दिविषज्जयैषि वेदे गृहीते दिदिजेन विप्राः श्रुतिस्थिरा विस्मृतवेदमन्त्राः सांध्यानि कर्माण्यपि नैव चक्रुः क्षितिस्त्ववेदाध्ययना बभूव कृतेषु मन्त्रेष्वखिलेषु पूजायज्ञादिभूमौ न कृतं मनुष्यैः सुराशक्तास्तदलाभखिन्ना दैत्येन युद्धे बलिना जिताश्च त्यक्त्वा दिवं ते गिरिगह्वरेषु निलीय वर्षाणि बहूनि निन्युः वृष्टेरभावाद्धरणी च शुष्कजलाशया तर्षणि पीडिता भूत् सर्वे त्रिशार्ताश्च हिमाद्रिमेत्य त्वां ध्यानपूजानुतिभिर्भजन्तः प्रसादयामासुरनेककोटि ब्रह्माण्डकर्त्रीम् अखिलार्तिहन्त्रीम् दृष्टा दयार्द्राक्षिशता त्वमेभिः कृपाश्रुवर्षैर्नवरात्रमुर्व्याम् जलाशयान् पूर्णजलांश्च कर्थ जनाशताक्षीत्यभिधां ददुस्तीम् क्षुत्पीडितानां च चराचराणां सर्वत्र नानाविधमन्नमिष्टम् स्वादूनि मूलानि फलानि चादाः शाकम्भरीति प्रतिता ततो भूः दैत्यस्तु विज्ञाय समस्तमस्त्रशस्त्रैः ससैन्यप्रहरन् वपुस्ते रणाङ्गणे सायकविद्धगात्रः सशब्दमुर्व्यां तरुवत्पपात स चासुरात्मा खलु वेदमन्त्रान् चिरं पठं स्वामभिवीक्षमाणः गतायुराविश्य परात्मनि त्वय्यवाप्पमुक्तिं मिषतां सुराणां वेदान् हृदानब्ज भवानने त्वं पुनश्च निक्षिप्य जगत्सुरक्षां कृत्वानुता देवगणैर्नरैश्च तुष्टातिरोभू करुणार्द्रनेत्रां भक्तस्य वै दुर्गतिनाशिनी त्वं सुखप्रदा दुर्गमहन्त्रिमातः दुर्गेति नाम्ना विदिता च लोके विचित्ररूपास्तव देवि लीलाः कोऽप्यस्ति चित्ते मम दुर्गमोऽयं ज्ञातस्त्वया नैव मया तु देवि यः सन्ततं द्रुह्यति मे तमाशु संहृत्य मां रक्ष नमो नमस्ते सर्वत्र देवीनाम संकीर्तनं श्रीमहादेव्यै नमः।